श्री प्रत्यंगिरा कवचम्। देव्युवाच। भगवन् सर्वधर्मज्ञ सर्वशास्त्रार्थपारग देव्याः प्रत्यंगिरायाश्च कवचं यत्प्रकाशितं सर्वार्थसाधनं नाम कथयस्व मयि प्रभो। श्रीभैरव उवाच। शृणु देवी प्रवक्ष्यामि कवचं परमाद्भुतं सर्वार्थसाधनं नाम त्रैलोक्ये चादिदुर्लभम् सर्वसिद्धिमयं देवी सर्वैश्वर्यप्रदायकं पठनाश्रवणात्मत्यैस्त्रैलोक्यैश्वर्यभाग् भवेत्। सर्वार्थसाधकस्यास्य कवचस्य ऋषिः शिवः छन्दोर्विराट्पराशक्तिर्जगद्धात्री च देवता धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। प्रणवं मे शिरः पातु वाग्भवं च ललाटकम् ह्रीं पादु दक्षनेत्रं मे लक्ष्मीर्वामं सुरेश्वरी प्रत्यंगिरा दक्षकर्णं वामे कामेश्वरी तथा लक्ष्मी प्राणं सदा पातु बन्धनं पातु केशवः गौरी तुरसनां पातु कण्ठं पातु महेश्वरः स्कन्धदेशं रतिः पातु भुजौ तु मकरध्वजः शङ्खं निधिकरः पातु वक्षः पद्मनिधिस्तथा ब्राह्मी मध्यं सदा पातु नाभिं पातु महेश्वरी कौमारी पृष्ठदेशं तु गुह्यं रक्षतु वैष्णवी वाराही च कटिं पातु चैन्द्रे पातु पदद्वयं भार्यां रक्षतु चामुण्डा लक्ष्मी रक्षतु पुत्रकान् इन्द्रः पूर्वे सदा पातु आग्नेयामग्निदेवता याम्ये यमः सदा पातु नैऋत्यां निरृतिस्तथा पश्चिमे वरुणः पातु वायव्यां वायुदेवता सौम्यां सोम सदा पातु चैशान्यां ईश्वरो विभुः ऊर्ध्वं प्रजापतिः पातु ह्यधश्चानं तदेवता राजद्वारे श्मशाने च अरण्ये प्रान्तरे तथा जले स्थले चान्तरिक्षे शत्रूणां निवहे तथा एताभिः सहिता देवी चतुर्बीजा महेश्वरी प्रत्यंगिरा महाशक्तिः सर्वत्र मां सदावतु। इति ते कथितं देवी सारात् सारं परात्परं सर्वार्थसाधनं नाम कवचं परमाद्भुतम्। अस्यापि पठनात् सद्यः कुबेरोऽपि धनेश्वरः इन्द्राद्या सकला देवा धारणात् पठनाद्यतः सर्वसिद्धीश्वरा सन्तः सर्वैश्वर्यमवाप्नुयुः। पुष्पाञ्जल्यष्टकं दत्त्वा मूलेनैव सकृत् पठेत् संवत्सरकृतायास्तु पूजायाः फलमाप्नुयात्। प्रीतिमन्योन्यतः कृत्वा कमला निश्चला गृहे वाणी च निवसेद्वक्त्रे सत्यं सत्यं न संशयः। यो धारयति पुण्यात्मा सर्वार्थसाधनाभिधं कवचं परमं पुण्यं सोऽपि पुण्यवतां वरः। सर्वैश्वर्ययुतो भुक्त्वा त्रैलोक्यविजयी भवेत्। पुरुषो दक्षिणे बाहु नारी वामभुजे तथा बहुपुत्रवती भूत्वा धन्यापि लभते सुतम्। ब्रह्मास्त्रादीनि शस्त्राणि नैव क्रन्दन्ति तत्तनम्। एतत्कवचमज्ञात्वा यो जपेत् परमेश्वरीं दारिद्र्यं परमं प्राप्य सोचिरात् मृत्युमाप्नुयात्। इति श्रीकवचस्तोत्रं सम्पूर्णम्। श्री प्रत्यंगिरा कवचम्। देवदेव महादेव सर्वज्ञ करुणानिधे प्रत्यंगिरायाः कवचं सर्वरक्षाकरं नृणाम्। जगन्माङ्गलिकं नाम प्रसिद्धं भुवनत्रये सर्वरक्षाकरं नृणां रहस्यमपि तद्वद। शिव उवाच। शृणु कल्याणि वक्ष्यामि कवचं शत्रुनिग्रहम्। परप्रेक्षितकर्माणि तत्र शल्यादिवत्क्षणम्। महाभिचारशमनं सर्वकार्यप्रदं नृणाम्। परसेनासमूहे च राज्ञा मुक्तिस्य मण्डलात्। जपमात्रेण देवेशी सम्यगुच्चाडनं भवेत्। सर्वतन्त्रप्रशमनं कारागृहविमोचनं। क्षयापस्मारकुष्ठादितापज्वरनिवारणम्। पुत्रदं धनदं श्रीदं पुण्यदं पापनाशनम्। वश्यप्रदं महाशाख्यां विशेषात् शत्रुनाशनम्। सर्वरक्षापरं शून्यग्रहपीडाविनाशनम्। बिन्दुत्रिकोणं त्वचपञ्चकोणं दलाष्टकं षोडशपत्रवृत्तं। महीपुरेणावृतमम्बुजाक्षि लिखेद्मनोरञ्जनमग्रतोऽपि। यां यां पुरीं याति रिपुप्रयोगात् स्वतं निवृत्त्या रघुनाथबीजात्। महीपुरात् पूर्वमेव द्वात्रिंशं पत्रमालिखेत्। अन्तरे भूपुरं लेख्यं कोसग्रे करां च मालिखेत्। भद्रकाளிमणुं लेख्यं मन्त्रं प्रत्यङ्गिरात्मकम्। भद्रकालियुक्तमार्गेण पूज्यां प्रत्यङ्गिरां शिवाम्। रक्तपुष्पैर्समभ्यर्च्य कवचं जपमाचरेत्। सहृत्पठनमात्रेण सर्वशत्रून् विनाशयेत्। सत्रवच्च पलायन्ते तस्य दर्शनमात्रतः। मासमात्रं जपेद्देवी सर्वशत्रून् विनाशयेत्। यां कल्पयन्तेऽप्यदिशं रक्षेत् काली त्वधर्विणी। रक्षेत् करालद्वाग्नेयां सदा मां सिंहवाहिनी। यां यां दिशं सदा रक्षेत् कश्च ज्वाला स्वरूपिणी। नैऋत्यां रक्षतु सदा मास्मां रुद्रो नघान च। वारुण्यां रक्षतु मम प्रजां च पुरुषार्थिनी। वायव्यां रक्षतु सदा पातु धान्यो ममाखिला। दंष्ट्राकरालवदना कौबेर्यां बडवानला। ईशान्यां मे सदा रक्षेद्वीणां चान्यन्निबर्हणा। उग्रा रक्षेत्ततो बाहू मायामन्त्रस्वरूपिणी। ऊर्ध्वं कपालिनी रक्षेत् क्षं ह्रीं हुं फट् स्वरूपिणी। अधा मे विदिशं रक्षेद्गुरुकुल्ला कपालिनी। प्रविच्चित्ता सदा रक्षेद्दिवारात्रं विरोधिनी। कुरुकुल्ला तु मे पुत्रान् बान्धवानुग्रहरूपिणी। प्रविदीप्तग्रहं रक्षेद्माता पुत्रां च सर्वदा। स्वभृत्यान्मे सदा रक्षेत् पायात् सा मे पशूधनात्। अजिता मे सदा रक्षेत्तपराजितकामदा। केशं रक्षेत् सखा प्राणी द्विनेत्रा काचरात्रिका। हालं पातु महाक्रूरा वेगकेशी शिरोरुहान्। भ्रुवं मे क्रूरवदना माया चण्डिभिरचण्डिका। श्रोत्रयोर्युगलं पातु तथा मे शङ्खकुण्डला। प्रेतचित्यासना देवी पायाद्नेत्रयुगं मम। मम नासायुगद्वन्द्वं पातु मे शिखिवाहना। कपोलौ मे सदा पातु बृहवच्चावछेदिरे। ऊर्ध्वौष्टं तु सदा पादु तदस्येव विभुर्धिया। अथर्वोष्टं सदा पादु आज्ञातस्तेव शोजनः। दन्तपङ्क्तित्वं पातु ब्रह्मरूपी करालिनी। वाचं वागीश्वरी रक्षेद्रसनां जननी मम। कपालं पातु मेन्द्राणी धनुवृच्छस्वकेलिका। कर्णस्थानं मम सदा रक्षतां कम्बुकन्धरा। कण्ठध्वनिं सदा पातु नाथ ब्रह्ममयी मम। जठरं नेत्रपुत्री मे वक्षः पातु च कान्तिनी। पातु मे भुजयोर्मूलं जातवेदस्वरूपिणी। दक्षिणां मे भुजं पातु सततं कालरात्रिका। वामं भुजं वामकेशी पारयन्ती परावती। पातु मे कूर्बुरद्वन्द्वं मनस्तद्वाभिता सती। वाचं वागीश्वरी रक्षेद्रसनां जननी मम। वज्रेश्वरी तथा पातु प्रोक्रोष्टयुगलं मम। मणिद्वयं सदा पातु धूम्रा शत्रुजिगांसया। पायात्करतराद्वन्द्वं कदम्बवनवासिनी। वामपाण्यङ्गुली पातु हिनस्ति परशासनम्। सव्यपाण्यङ्गुली पातु यदवैष चतुष्पती। नाभिं नित्या सदा पातु ज्वाला भैरवरूपिणी। पञ्चाशत्पीठनिलया पातु मे पार्श्वयोर्युगम्। पृष्ठं प्रज्ञेश्वरी पातु कटिं स्वस्तनिदम्बिनी। गुह्या आनन्दरूपा च कण्ठं ब्रह्माण्डनायकी। पायान्मम बुधस्थानान्यिन्दुमौलिमणिशुभा। बीजं मम सदा पातु दुर्गा दुर्गार्तिहारिणी। ऊरु मे पादु शान्ता त्वं प्रत्यक्षं च स्वरूपिणी। वाणी दुर्गा सदा पातु जानुनी वनवासिनी। जङ्घाकण्ठद्वयं पातु यस्य जामीशबाधिनाः। गुल्फयोर्युगलं पातु योऽस्मान् द्वेष्टिवधस्वतम्। सर्वाङ्गं पातु वाणी या सर्वप्रहृतिरूपिणी। मन्त्रं प्रत्यङ्गिरा कृत्या कृत्या च सत्कृता। सर्वसिद्धिमवाप्नोति सर्वत्र विजयी भवेत्। एकवृत्तिं जपेद्देवी सर्वऋज्यपदा भवेत्। महाज्वरे सप्तरात्रम् उच्चाटने मासमातृका। महाव्याधिनिवृत्तस्य मण्डलं जपमाचरेत्। पुत्रकार्ये मासमात्रं महाशत्रुत्वमण्डलात्। युद्धकार्ये मण्डलं स्यात् धार्यं सर्वेषु कर्मसु। अस्मिन् यज्ञे समावाह्य रक्तपुष्पैः समर्चयेत्। देवदेवि महादेवी मम शत्रून् विनाशय। त्रिकालं रक्ष मां देवी पठतां पापनाशनम्। सर्वशत्रुक्षयकरं सर्वव्याधिविनाशनम्। इदं तु कवचं ज्ञात्वा जपेत् प्रत्यङ्गिरहारुचम्। मन्त्रस्य रूपा कवचम् एककालं पठेद्यदि। भद्रकाली प्रसन्नात्मा सर्वाभीष्टं ददाति च। श्री प्रत्यङ्गिरा कवचम्। देव्युवाच भगवन् सर्वधर्मज्ञ सर्वशास्त्रार्थपारग देव्याः प्रत्यङ्गिरायाश्च कवचं यत्प्रकाशितं सर्वार्थसाधनं नाम कथयस्व मयि प्रभो। श्रीभैरव उवाच शृणु देवी प्रवक्ष्यामि कवचं परमाद्भुतं सर्वार्थसाधनं नाम त्रैलोक्ये चादिदुर्लभं सर्वसिद्धिमयं देवी सर्वैश्वर्यप्रदायकं पठनाश्रवणात्मत्यैस्त्रैलोक्यैश्वर्यभाग् भवेत्। सर्वार्थसाधकस्यास्य कवचस्य ऋषिः शिवः छन्दोर्विराट्पराशक्तिर्जगद्धात्री च देवता धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। प्रणवं मे शिरः पातु वाग्भवं च ललाटकम्। ह्रीं पादु दक्षनेत्रं मे लक्ष्मीर्वामं सुरेश्वरी प्रत्यङ्गिरा दक्षकर्णं वामे कामेश्वरी तथा लक्ष्मी प्राणं सदा पातु बन्धनं पातु केशवः। गौरी तुरसनां पातु कण्ठं पातु महेश्वरः। स्कन्धदेशं रतिः पातु भुजौ तु मकरध्वजः। शङ्खं निधिकरः पातु वक्षः पद्मनिधिस्तथा ब्राह्मी मध्यं सदा पातु नाभिं पातु महेश्वरी। कौमारी पृष्ठदेशं तु गुह्यं रक्षतु वैष्णवी। वाराही च कटिं पातु चैन्द्रे पातु पदद्वयं। भार्यां रक्षतु चामुण्डा लक्ष्मी रक्षतु पुत्रकान्। इन्द्रः पूर्वे सदा पातु आग्नेयामग्निदेवता। याम्ये यमः सदा पातु नैऋत्यां निरृतिस्तथा। पश्चिमे वरुणः पातु वायव्यां वायुदेवता। सौम्यां सोम सदा पातु चैशान्यां ईश्वरो विभुः। ऊर्ध्वं प्रजापतिः पातु ह्यधश्चानं तदेवता। राजद्वारे श्मशाने च अरण्ये प्रान्तरे तथा जले स्थले चान्तरिक्षे शत्रूणां निवहे तथा। एताभिः सहिता देवी चतुर्बीजा महेश्वरी प्रत्यङ्गिरा महाशक्तिः सर्वत्र मां सदावतु। इति ते कथितं देवी सारात् सारं परात्परं सर्वार्थसाधनं नाम कवचं परमाद्भुतम्। अस्यापि पठनात् सद्यः कुबेरोऽपि धनेश्वरः इन्द्राद्या सकला देवा धारणात् पठनाद्यतः सर्वसिद्धीश्वरा सन्तः सर्वैश्वर्यमवाप्नुयुः। पुष्पाञ्जल्यष्टकं दत्त्वा मूलेनैव सकृत् पठेत्। संवत्सरकृतायास्तु पूजायाः फलमाप्नुयात्। प्रीतिमन्योन्यतः कृत्वा कमला निश्चला गृहे वाणी च निवसेद्वक्त्रे सत्यं सत्यं न संशयः। यो धारयति पुण्यात्मा सर्वार्थसाधनाभिधं कवचं परमं पुण्यं सोऽपि पुण्यवताम्बरः। सर्वैश्वर्ययुतो भुक्त्वा त्रैलोक्यविजयी भवेत्। पुरुषो दक्षिणे बाहु नारी वामभुजे तथा बहुपुत्रवती भूत्वा धन्यापि लभते सुतम्। ब्रह्मास्त्रादीनि शस्त्राणि नैव क्रन्दन्ति तत्तनम्। एतत्कवचमज्ञात्वा यो जपेत् परमेश्वरीं दारिद्र्यं परमं प्राप्य सोचिरात् मृत्युमाप्नुयात्। इति श्रीकवचस्तोत्रं सम्पूर्णम्।